ॐ श्रीगणेशाय नमः अथ श्रीनवग्रहस्तोत्रं जपाकुसुमशङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्खतुषाराभं क्षीरोदारणवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तन्तं मङ्गलं प्रणमाम्यहं रूपेणा प्रतिमं बुधं सौम्यं सौम्यगुणोपेतन्तं बुधं प्रणमाम्यहं देवानां च ऋषीणाञ्च गुरुङ्काञ्चन सन्निभम् बुद्धिभूतं त्रिलोकेशं तन्नमामि बृहस्पतिं हिमकुन्दमृडालाभं दैत्यानां गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं तं राहुं प्रणमाम्यहं पलाशपुष्पशङ्कासन्तारकागृहमस्तकं रौद्रं रौद्रात्मकं घोरन्तङ्केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वाय दिवा रात्रौ विघ्नशान्तिर्भविष्यति नरनारे नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनं महर्षिव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्